हरिः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनान् भीतो मोक्षीयमामुतः मृत्युञ्जय महादेव त्राहि मां शरणागत जन्म मृत्युजरा व्याधि पीडितं कर्मबन्धनैः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः सद्गुरु साईनाथ देवताभ्यो नमः सायं भोजनार्थे ध्यानावाहनं समर्पयामि विलेपनार्थे चन्दनं स्वाङ्गन्धर्पाघाणंस्तवामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजात्पितवान्यक्षमादमुच्यत चन्दनं समर्पयामि चन्दनोऽस्य परि अक्षतान् समर्पयामि आहिरिव भोगैः व्रजेति वा पुञ्जायाहेतेन्दरिबाधमानः हस्तगणोऽप्यशवाप्पयोनान् पितवान् पुमान् पुमाग्ंसां परिपातु पृषवताः हरिद्राकुङ्कुमपरिमलद्रव्याणि समर्पयामि अभिरगुलानं समर्पयामि पुष्पसमर्पणम् ओखधीः प्रतिमोदधवां दुःखपावतीः प्रसूवरीः अशवा एव सायितवारीर्भेरुधाः पार इष्णवाः ऋतकालोद्भवति पुष्पं समर्पयामि सायङ्काले उपहारणे वेद्यं निवेदयामि